बिंदु उपनिषत्। ओम सहनावतु सहनौ भुनक्तु सवीर्यकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 हरि ओम। मनो हि द्विविधं प्रोक्तं शुद्धं च शुद्धमेव च अशुद्धं कामसङ्कल्पं शुद्धं कामविवर्जितम्। मनो एव मनुष्याणां कारणं बन्धमोक्षयो बन्धाय विषयासक्तं मुक्ते निर्विषयं स्मृतम्। यतो निर्विषयस्यास्य मनसो मुक्तिरिष्यते ततो निर्विषयं नित्यं मनं कार्यमोचन। निरस्त विषयासङ्ग सन्निरुद्धं मनोहृदे यदा आत्मा यदा यात्यात्मनो भावं तदा तत्परं पदम्। तावदेवं निरुद्धोऽप्यं यावद्धृतिं गतं चेयं यतज्ज्ञानं च ध्यानं च शेषो न्यायश्च विस्तरे। नैवं चिन्त्ये च चाचिन्त्ये न चिन्त्ये चिन्त्यमेव च नैवं चिन्त्ये नाचिन्त्ये न चिन्त्ये चिन्त्यमेव च। पक्षपाता विनिर्मुक्तं ब्रह्म सम्पद्यते तदा सूर्येण सदयोद्योगमसुरं भावयेत् परम् असुरेणानुभावेन न भावो भावयिष्यति। तदेव निष्कलं ब्रह्म निर्विकल्पं निरञ्जनं तद्ब्रह्माहमीति ज्ञात्वा ब्रह्म सम्पद्यते ध्रुवम्। निर्विकल्पम् अनन्तं च यत् दृष्टान्तवर्जितम् अप्रियमनादिं च यद्वत्ता मुच्यते बुधे। न निरोधो न चोत्पत्ति न बद्धो न च साधक न मोक्षो न वै मुक्तम् इति स परमार्थद। एकमेवात्मा मन्तव्यं जाग्रत्स्वप्नसुप्तिषु स्थानत्रयेति तस्यं पुनर्जन्म न विद्यते। एक एव हि भूतात्मा भूते भूतिव्यवस्थिता एकदा बहुधा चैवं दृश्यते जलचन्द्रवत्। घटं समृद्धमाकाशं नियमानो घटे यथा घटो नीतिनाकाशं तज्जीवो नवो घटोपद्ये विदाकारं विद्यमानं पुनः पुनः तद्वेदेन स जानाति च नित्यश। सद्मायावृतो नैवं तमसा याति पुष्करे दिने तमसि चैकत्वमेकं एवानुपश्यति। शब्दाक्षरं परं ब्रह्म तस्मिन् क्षिणेदक्षरं तद्विद्यानाक्षरं ध्यायेत् यदि चेच्च शान्तिमात्मने। दिवे वेदितव्ये तु शब्दब्रह्मं परं च एतं शब्दब्रह्मणि निष्णातं परं ब्रह्मादिगे गच्छति। ग्रन्थम् अभ्येष्य मेधावी ज्ञानविज्ञानतत्परं फलामिमं धान्यार्थे त्यजेत् ग्रन्थमशेषत्। गवामनेकवर्णानां शिरस्याप्येकवर्णता शिरपवत्पश्यति ज्ञानं निगनस्तु गवां यत्। घृतमेव पयसे निगुणं भूते भूते च वसति ज्ञानं सततं मनसि मन्थयित्वव्यं मनो मन्थानभूतेन। ज्ञाननेत्रं समादाय शुद्धरेत् वियवत्परं निष्कलं निश्चलं शान्तं तद्ब्रह्ममिति स्मृतम्। सर्वोदादिवासं यद्भूतेषु च वसत्येऽपि सर्वानुग्राहकत्येनं तदम्येहं वासुदेव। न स न
भातु स नवो भुनक्तु सवीर्यै कर्वावयै तेजस्विनावधीतमस्तु मा विद्विषावै। ओम शान्ति शान्ति शान्ति। इति कृष्ण यजुर्वेद अमृत बिन्दु उपनिषद समाप्तम्।